न धातुलोपार्द्रधातुके किल च विधिवेवि फलोऽनन्तर संयोगः मुखनासिका वचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाञ्जलो ईदुले द्विवचनं प्रगृह्यं रथसोमाशे निपालते आचना ॐ समृद्धौ सौकल्यसे तावनाशे पुनः ॐ ईदुलौ च सप्तम्यर्थे दादाग्व आद्यन्तवदेकस्मिन् तरक्तमपौखः बहुगुणवतु डतिसङ्ख्या स्नाता षट् डति च त्यक्तवतो निष्ठा सर्वादीनि सर्वनामानि विभाषादिक्समासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे, बहु बहु समासे द्वन्द्वे च पूर्वपरापरदक्षिणोत्तरापराधराणिव्यवस्थायां संज्ञायां संज्ञादिजनाख्यायाम् अन्तरं बहिर्योगोपसंज्ञानयोः स्वरादिनिपातमव्ययं तद्धितश्च सर्वविभक्तिः कृन्मेजन्तः त्वातो सुनः अव्ययीभावश्च सुनामस्थानं सुडनपुंसकस्य न इकेन लिखनसम्प्रसारणं आद्यन्तौ टकितौ मिलचौन्त्यपरः के चैघ्रस्वादेशे षष्ठीस्थाने योगा स्थानेन्तरतमः उरण्ड्रपरः अलोन्त्यस्य निच्च आदेःपरस्य अनेकाश्चित् सर्वस्य नल्विदौ अच परस्मिन् पूर्वविदो न पदान्तदुर्वचनवरे यदोपस्वरसवर्णानुस्वार्गदीर्घजुर्विदुषु दुर्वचनेचि अदर्शनं लोपः प्रत्ययस्य लुक्षलपः लोपे प्रत्ययलक्षणम् अनुमताङ्गस्य असोन्त्यादिति अलोन्त्यात् पूर्वपधा तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य स्वं रूपं शब्दस्यात् शब्दशज्ञा अनुजित्सवर्णस्य च प्रत्ययः तपरस्तत्कालस्य आदिरन्त्येन सहेता येन विदिस्तदन्तस्य वृद्धिर्यस्य चामदिस्तद्वृद्धं त्यदादीनि च ये ವೃದ್ಧಿರ್ಯಂತವದೀ ಪ್ರತ್ಯುಕ್ ಪಂಚದಶಸೂತ್ರ ಪ್ರಥಮ ಪಾ ಅಷ್ಟಾಧ್ಯಾ ಜಗನ್ಮಿತ್ಮತ್ಥಿತ್ತ ವೇದನ ತಸ್ಮೈ ಪಾ ನಮ